चरकसंहिता सूत्रस्थानं 27. अन्नपानविधि अध्यायः। अथातोऽन्नपानविधिमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। अथ कृतान्नवर्गः। क्षुतृष्णाग्लानिदौर्बल्यकुक्षिरोगज्वरापहा स्वेदाग्निजननी पेया वातवर्चोऽनुलोमनी तर्पणी ग्राहिणी लघ्वी हृद्या चापि विलेपिका मण्डस्तु दीपयत्यग्निं वातैः चाप्यनुलोमयेत् मृदुकरोति स्रोतांसि स्वेदं संजनयत्यपि लङ्घितानां विरिक्तानां जीर्णे स्नेहे च तृष्यताम् दीपनत्वाल्लघुत्वाच्च मण्डः स्यात् प्राणधारणः लाजपेया श्रमघ्नीतु क्षामकण्ठस्य देहिनः तृष्णातिसारशमनो धातुसाम्यकरः शिवः लाजमण्डोऽग्निजननो दाहमूर्च्छानिवारणः मन्दाग्निविषमाग्नीनां बालस्थविरयोषितां देयश्च सुकुमाराणाल्लाजमण्डः सुसंस्कृतः क्षुत्पिपासापः पथ्यः शुद्धानाञ्च मलापहः श्रुतः पिप्पलिशुण्ठिभ्यां युक्तो लाजाम्लदाडिमैः कषायमधुराः शीता लघवो लाजसक्तवः सुधौतः प्रसृतः स्विन्नः सन्तप्तश्चौदनो लघुः भृष्टतण्डुलमिच्छन्ति गरश्लेष्मामयेष्वपि अधौतोऽप्रसृतोऽस्विन्नः शीतश्चाप्योदनो गुरुः मांसशाकवसातैलघृतमज्जफलौदनाः बल्याः सन्तर्पणा हृद्या गुरवो बृंहयन्ति च तद्वन्माशतिलक्षीरमुद्गसंयोगसाधिताः कुल्माषा गुरवो रूक्षा वातला भिन्नवर्चसः स्विन्नभक्ष्यास्तु ये केचित् सौप्यगौधूमयाविकाः भिषक्तेषां यथा द्रव्यमादिशेत् गुरुलाघवम् अकृतं कृतयूषै च तनुं सांस्कारिकं रसं सूपमम्लमनम्लै च गुरुं विद्याद्यथोत्तरम् सक्तवो वातलारूक्षा बहुवर्चोऽनुलोमिनः तर्पयन्ति नरं सद्यः पीताः सद्यो बलाश्च ते मधुरा लघवः शीताः सक्तवः शालिसम्भवाः ग्राहिणो रक्तपित्तघ्नास्तृष्णाच्छर्दिज्वरापहाः हन्याद्व्याधीन् यवापूपो यावको वाट्य एव च उदावर्तप्रतिष्याय कासमेहगलग्रहान् धानासंज्ञास्तु ये भक्ष्याः प्रायस्ते लेखनात्मकाः शुष्कत्वात्तर्पणाश्चैव विष्टम्भित्वाच्च दुर्जराः विरूढधानाशष्कुल्यो मधुक्रोडाः सपिण्डकाः पूपाः पूपलिकाद्याश्च गुरवः पैष्टिकाः परम् फलमांसवसाशाकपललक्षौद्रसंस्कृताः भक्ष्या वृष्याश्च बल्याश्च गुरवो बृहणात्मकाः वेशवारो गुरुः स्निग्धो बलोपचयवर्धनः गुरवस्तर्पणावृष्याः क्षीरेक्षुरसपूपकाः सगुणाः सतिलाश्चैव सक्षीरक्षौद्रशर्कराः भक्ष्यावृष्याश्च बल्याश्च परन्तु गुरवः स्मृताः सस्नेहाः स्नेहसिद्धाश्च भक्ष्या विविधलक्षणाः गुरवस्तर्पणावृष्या हृद्या गौधूमिका मताः संस्काराल्लघवः सन्ति भक्ष्या गौधूमपैष्टिकाः धानापर्पटपूपाद्यास्तान् बुद्ध्वा निर्दिशेत् तथा पृथुका गुरवो भृष्टान् भक्षयेदल्पशस्तुतान्
यावाविष्टभ्यजीर्यन्ति सरसा भिन्नवर्चसः सूप्यान्नविकृता भक्ष्या वातला रूक्षशीतलाः सकटुस्नेहलवणानल्पशो भक्षयेत्तु तान् मृदुपाकाश्च ये भक्ष्याः स्थूलाश्च कठिनाश्च ये गुरवस्ते व्यतिक्रान्तपाकाः पुष्टिबलप्रदाः द्रव्यसंयोगसंस्कारं द्रव्यमानं पृथक् तथा भक्ष्याणामादिशेद्बुद्ध्वा यथा स्वं गुरुलाघवम् नानाद्रव्यैः समायुक्तः पक्वामक्लिन्नभर्जितैः विमर्दको गुरुर्हृद्यो वृषो बलवतां हितः रसाला ब्रूहणी वृषा स्निग्धा बल्या रुचिप्रदा स्नेहनन्तर्पणं हृद्यं वातघ्नं सगुणं दधि द्राक्षाखर्जूरकोलानां गुरुविष्टम्बिपानकं परूषकाणां क्षौद्रस्य यच्चेक्षुविकृतिं प्रति तेषां कट्वम्लसंयोगान् पानकानां पृथक् पृथक् द्रव्यं मानै च विज्ञाय गुणकर्माणि चादिशेत् कट्वम्लस्वादुलवणा लघवो रागशाळवाः मुखप्रियाश्च हृद्याश्च दीपना भक्तरोचनाः आम्रामलकलेहाश्च ब्रूहणा बलवर्धनाः रोचनास्तर्पणाश्चोक्ताः स्नेहमाधुर्यगौरवात् बुद्ध्वा संयोगसंस्कारं द्रव्यमानञ्च तच्छ्रितं गुणकर्माणि लेहानां तेषां तथा वदेत् रक्तपित्तकफोत्क्लेदि शुक्तं वातानुलोमनं कन्दमूलफलाद्यै च तद्वद्विद्यात्तदासुतम् शिण्डाकी चासुतै चान्यत् कालाम्लं रोचनल्लघु विद्याद्वर्गं कृतान्नानामेकादशतमं विशक् इति कृतान्नवर्ग एकादशः कषायानुरसं स्वादु सूक्ष्ममुष्णं व्यवायि च पित्तलं बद्धवीन्मूत्रं न च श्लेष्माभिवर्धनम् वातघ्नेषूत्तमं वल्यं त्वचं मेधाग्निवर्धनं तैलं संयोगसंस्कारात् सर्वरोगापहं मतम् तैलप्रयोगादजरा निर्विकारा जितश्रमाः आसन्नतिबलाः संख्ये दैत्याधिपतयः पुरा ऐरण्डतैलं मधुरं गुरुश्लेष्माभिवर्धनं वातासृग्गुल्महृद्रोगजीर्णज्वरहरं परं कटूष्णं सार्षपं तैलं रक्तपित्तप्रदूषणं कफशुक्रानिलहरं कण्डूकोठविनाशनम् प्रियालतैलं मधुरं गुरुश्लेष्माभिवर्धनं हितमिच्छन्ति नात्यौष्ण्यात् संयोगे वातपित्तयोः आतस्यं मधुराम्लं तु विपाके कटुकं तथा उष्णवीर्यं हितं वाते रक्तपित्तप्रकोपणम् कुसुम्भतैलमुष्णै च विपाके कटुकं गुरु विदाहि च विशेषेण सर्वदोषप्रकोपणम् फलानां यानि चान्यानि तैलान्याहारसंविधौ युज्यन्ते गुणकर्मभ्यां तानि ब्रूयाद्यथा फलम् मधुरो ब्रूहणो वृषो बल्यो मज्जा तथा वसा यथा सत्वं तु शैत्योष्णे वसामज्ञोर्विनिर्दिशेत् सस्नेहं दीपनं वृष्यमुष्णं वातकफापहं विपाके मधुरं हृद्यं रोचनं विश्वभेषजम् श्लेष्मला मधुरा चार्द्रा गुर्वी स्निग्धा च पिप्पली सा शुष्का कफवातघ्नी कटूष्णा वृष्यसम्मता नात्यर्थमुष्णं मरीचमवृष्यं लघुरोचनं छेदित्वाच्छोषणत्वाच्च दीपनं कफवातजित् वातश्लेष्मविबन्धघ्नं कटूष्णं दीपनं लघु हिङ्गुशूलप्रशमनं विद्यात्पाचनरोचनम् रोचनं दीपनं वृष्यै चक्षुष्यमविदाहि च
त्रिदोषघ्नं समधुरं सैन्धवं लवणोत्तमम् सौक्ष्म्यादौष्ण्याल्लघुत्वाच्च सौगन्ध्याच्च रुचिप्रदं सौवर्चलं विबन्धघ्नं हृद्यमुद्गारशोधि च तैक्ष्ण्यादौष्ण्याद्व्यवायित्वाद्दीपनं शूलनाशनम् ऊर्ध्वै चाधश्च वातानामानुलोम्यकरं बिडम् सतिक्तकटुसक्षारं तीक्ष्णमुत्क्लेदि चौद्भिदं न काललवणे गन्धः सौवर्चलगुणाश्च ते सामुद्रकं समधुरं सतिक्तं कटुपांशुजं रोचनल्लवणं सर्वं पाकिस्रंस्यनिलापहम् हृत्पाण्डुग्रहणीरोगप्लीहानाहगलग्रहान् कासं कफजमर्षांसि यावशूको व्यपोहति तीक्ष्णोष्णो लघुरूक्षश्च क्लेदी पक्ताविदारणः दाहनो दीपनश्चेत्ता सर्वः क्षारोऽग्निसन्निभः कारविकुञ्चिकाजाजि यवानी धान्यतुम्बुरु रोचनं दीपनं वात कफदौर्गन्ध्यनाशनम् आहारयोगिनां भक्तिनिश्चयो न तु विद्यते समाप्तो द्वादशश्चायं वर्ग आहारयोगिनाम् इत्याहारयोगिवर्गो द्वादशः शूकधान्यं शमीधान्यं समातीतं प्रशस्यते पुराणं प्रायशो रूक्षं प्रायेणाभिनवं गुरु यद्यदागच्छति क्षिप्रं तत्तल्लघुतरं स्मृतं निस्तुषै युक्तिभृष्टै च सूप्यं लघु विपच्यते मृतं कृशै चातिमेद्यं वृद्धं बालं विषैर्हतम् अगोचरभृतं व्यालसूदितं मांसमुत्सृजेत् अतोऽन्यथाहितं मांसं रूहणं बलवर्धनम् प्रीणनः सर्वभूतानां हृद्यो मांसरसः परम् शुष्यतां व्याधिमुक्तानां कृशानां क्षीणरेतसां बलवर्णार्थिनां चैव रसं विद्याद्यथामृतम् सर्वरोगप्रशमनै यथास्वं विहितं रसं विद्यात्स्वर्यं बलकरं वयो बुद्धीन्द्रियायुषाम् व्यायामनित्याः स्त्रीनित्या मद्यनित्याश्च ये नराः नित्यं मांसरसाहारा नातुराः स्युर्न दुर्बलाः कृमिवातातपहतं शुष्कै जीर्णमनार्तवं शाकं निःस्नेहसिद्धै च वर्ज्यै यच्चापरिसृतं पुराणमामं संक्लिष्टं कृमिव्यालहिमातपैः अदेशकालजं क्लिन्नै यत् स्यात्फलमसाधु तत् हरितानां यथाशाकं निर्देशः साधनादृते मद्याम्बुगोरसादीनां स्वे स्वे वर्गे विनिश्चयः यदाहारगुणैः पानं विपरीतं तदिष्यते अन्नानुपानं धातूनां दृष्टं यन्न विरोधि च आसवानां समुद्दिष्टामशीतिं चतुरुत्तरां जलं पेयमपेयै च परीक्षानुपिबेद्धितं स्निग्धोष्णं मारुते शस्तं पित्ते मधुरशीतलं कफेनुपानं रूक्षोष्णं क्षये मांसरसः परम् उपवासाध्वभाष्यस्त्री मारुतातपकर्मभिः क्लान्तानामनुपानार्थं पयः पथ्यं यथामृतम् सुराकृशानां पुष्ट्यर्थमनुपानं विधीयते कार्श्यार्थं स्थूलदेहानामनुशस्तं मधूदकम् अल्पाग्नीनामनिद्राणां तन्द्राशोकभयक्लमैः मद्यमांसोचितानां च मद्यमेवानुशस्यते अथानुपानकर्मगुणान् प्रवक्ष्यामः अनुपानं तर्पयति प्रीणयति ऊर्जयति ब्रूहयति पर्याप्तिमभिनिर्वर्तयति भुक्तमवसादयति अन्नसङ्घातं भिनत्ति मार्दवमापादयति क्लेदयति जरयति सुखपरिणामितामाशु व्यवायितां चाहारस्योपजनयति इति भवति चात्र अनुपानं हितं युक्तं तर्पयत्याशु मानवं सुखं पचति चाहारमायुषे च बलाय च नोर्ध्वाङ्गमारुताविष्टा न हिक्का श्वासकासिनः न गीतभाष्याध्ययनप्रसक्ता नोरसिक्षताः
पिबेयुरुदकं भुक्त्वा तद्धि कण्ठोरसि स्थितं स्नेहमाहारजं हत्वा भूयो दोषाय कल्पते। अन्नपानैकदेशोऽयमुक्तः प्रायोपयोगिकः द्रव्याणि न हि निर्देष्टुं शक्यं कार्त्स्न्येन नामभिः। यथा नानौषधं किञ्चित् देशजानां वचो यथा द्रव्यं तत्तथा वाच्यमनुक्तमिह यद्भवेत्। चरः शरीरावयवाः स्वभावो धातवः क्रिया लिङ्गं प्रमाणं संस्कारो मात्रा चास्मिन् परीक्ष्यते। चरोऽनूपजलाकाशधन्वाद्यो भक्ष्यसंविधिः जलजानूपजाश्चैव जलानूपचराश्च ये। गुरुभक्ष्याश्च ये सत्त्वाः सर्वे ते गुरवः स्मृताः लघुभक्ष्यास्तु लघवो धन्वजा धन्वचारिणः। शरीरावयवाः सक्थि शिरः स्कन्धादयस्तथा सक्थिमांसाद् गुरुः स्कन्धस्ततः क्रोडस्ततः शिरः। वृषणौ चर्म मेढ्रै च श्रोणीवृक्कौ यकृद्गुदं मांसाद् गुरुतरं विद्याद्यथा स्वं मध्यमस्थि च। स्वभावाल्लघवो मुद्गास्तथा लावकपिजलाः स्वभावाद् गुरवो माषा वराह महिषास्तथा। धातूनां शोणितादीनां गुरुं विद्याद्यथोत्तरम् अलसेभ्यो विशिष्यन्ते प्राणिनो ये बहुक्रियाः। गौरवल्लिङ्गसामान्ये पुंसां स्त्रीणां तु लाघवं महाप्रमाणा गुरवः स्वजातौ लघवोऽन्यथा। गुरूणाल्लाघवं विद्यात् संस्कारात् सविपर्ययम् व्रीहेर्लाजा यथा च स्युः सक्तूनां सिद्धपिण्डिकाः। अल्पादाने गुरूणाय च लघूनाय चातिसेवने मात्राकारणमुद्दिष्टं द्रव्याणां गुरुलाघवे। गुरूणामल्पमादेयं लघूनां तृप्तिरिष्यते मात्रान् द्रव्याण्यपेक्षन्ते मात्रा चाग्निमपेक्षते। बलमारोग्यमायुश्च प्राणाश्चाग्नौ प्रतिष्ठिताः अन्नपानेन्धनैश्चाग्निर्ज्वलति वेति चान्यथा। गुरुलाघवचिन्तेयं प्रायेणाल्पबलान् प्रति मन्दक्रियाननारोग्यान् सुकुमारान् सुखोचितान्। दीप्ताग्नयः खराहाराः कर्मनित्या महोदराः ये नराः प्रतितांश्चिन्तयन्नावश्यं गुरुलाघवम्। हिताभिर्जुहुयान्नित्यमन्तरग्निं समाहितः अन्नपानसमिद्भिर्ना मात्राकालौ विचारयन्। आहिताग्निः सदापथ्यान्यन्तरग्नौ जुहोति यः दिवसे दिवसे ब्रह्म जपत्यथ ददाति च। नरन्निःश्रेयसे युक्तं सात्म्यज्ञं पानभोजने भजन्ते नामयाः केचिद् भाविनोऽप्यन्तरादृते। 36 सहस्राणि रात्रीणां हितभोजनः जीवत्यनातुरो जन्तुर्जितात्मा सम्मतः सताम्। प्राणाः प्राणभृतामन्नम् अन्नं लोकोऽभिधावति वर्णः प्रसादः सौस्वर्यै जीवितं प्रतिभा सुखम्। तुष्टिः पुष्टिर्बलं मेधा सर्वमन्ने प्रतिष्ठितं लौकिकं कर्म यद्वृत्तौ स्वर्गतौ यच्च वैदिकं। कर्मापवर्गे यच्चोक्तं तच्चाप्यन्ने प्रतिष्ठितं। तत्र श्लोकः अन्नपानगुणाः साग्र्या वर्गा 12 निश्चिताः सगुणान्यनुपानानि गुरुलाघवसंग्रहः अन्नपानविधावुक्तं तत्परीक्ष्यं विशेषतः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अन्नपानविधिर्नाम 17 अध्यायः।